ओम श्री गणेशाय नमः। अथ श्री महामृत्युंजय कवच विनियोगः। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छंदः। श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जूं शक्तिः सह कीलकं हौमिति तत्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जूं शः हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटहृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कंधरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापति पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्दकघातकः। जागरूकोऽवताज्ञानो जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युंजयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युंजयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ओं जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ओं जुं सहं मृत्युंजयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युंजय प्रसादतः। धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसंपदः। प्राप्नोति साधकः सद्यो
देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेश पितरं चानुतप्ययः अनुतापः पितुस्तीव्र विषं दहति यं सुतं जपादि विफलं तत्र दग्धशित्पुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जोंक्षः हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटहृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्
स्तनौ तारापति पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्दकघातकः जागरूकोऽवताज्ञानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सहं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेश
पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धशित्पुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्य संशयं शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जोंक्षः हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटवृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापति पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्दकघातकः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये
पायाद ओं जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ओं जुं सहं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं स्त्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धशित्पुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्य संशयं शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः
इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जों शः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटहृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापति पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्दकघातकः। जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्त मघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वं मृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः हं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेदुद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः।
इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव। व्यासकृतं श्रीपितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेश पितरं चानुतप्ययः। अनुतापः पितुस्तीव्र विषं दहति यं सुतं। जपादि विफलं तत्र दग्धशित्पुप्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम्। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जोंक्षः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटवृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापति पातु
वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दोरो मेन्दकघातकः जागरूकोऽवताज्ञानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सहं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेश पितरं चानुतप्ययः
अनुतापः पितुस्तीव्र विषं दहति यं सुतं जपादि विफलं तत्र दग्धशित्पुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्य संशयं शृण्वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ॐ जोंक्षः हौं शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटवृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापति पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्त मघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वं मृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ओं जुं महारुद्रो
देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः हं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धशित्पुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयं शृण्वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः
इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छिता नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यत तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जों शः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटहृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापति पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शरवः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानो जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्त मघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायात् आग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये पायात् ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः हं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेदुद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखे पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखीं लक्ष्मीं आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः।
इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव। व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादि विफलं तत्र दग्धशित्पुप्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येव कुर्वन्नेवावसीदति। यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति।